शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये अच्युताय नमः अनंताय नमः गोविंदनाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः ओम श्रीधराय नमः ओम भुवः ओम भुवः ओम सुवः ओम महः ओम जनः ओम तपः ओम गुरुसत्यं तस्य विदो वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापो ज्योतिरसो अमृतं ब्रह्म भूर्भुवस्वरो शुभाभ्यां शुभे शोभनमङ्गलपृथिव्यायां जम्बूद्वीपे भरतवर्षे शिखाब्धेर्मेरोर्दक्षिण दक्षिणदिग्भागे ईशान्यप्रदेशे श्रीक्रोधिनाम संवत्सरे वासरस्तु शुभवासरे शुभनक्षत्र शुभयोग शुभकर्णः एवं गणविशिष्टायां श्रीमान् गोत्रस्य पालाकुलगोत्रो भवस्यः सुभाषनामधेयस्य तस्य धर्मपत्नीनामधेयस्य लक्ष्मीनामधेयस्य सोनाक्षीनामधेयस्य सूरजनामधेयस्य सकुटुम्बस्य कावली गोत्रो भवस्यः नरसिंहानामधेयस्य ज्योति तस्य धर्मपत्नीनामधेयस्य ज्योतिनामधेयस्य तेजोनामधेयस्य चंद्रकलानामधेयस्य प्रदीप्तानामधेयस्य यादगिरीनामधेयस्य गोत्रं चिंतलल गोत्रो भवस्यः सकुटुम्बस्य अनुक्षेम स्थैर्य धैर्य वीर्य विजय अभय आयु आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्धार्थम इष्ट काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्धार्थम इष्ट काम श्री परिसिद्धि विनायक षोडशोपचार पूजा करिष्ये कलशमुखे विष्णु कंठे समास्तः मूले विश्वतो वृत्कदमेन हातियोधिः एतावानस्य महिमः अतोऽध्यायातुं शरद्रविः जन्नास्तब्धिपदे संचदुष्पताये नीलचंद्र ఇది పుత్ర అదే పుత్ర పోతారంలో పూజ చేసి లైన్లో విశ్వదావత్వః దానవోద్యర్థాతనమయే నాయ దక్షతే ఓమశివధమో రజతస్య మాకేతీయనః ఓం గణాన్వా గణపతిం భవామహే కవిం కవీనముపాష్టవస్తవం ज्येष्ठराजं ब्रह्मणस्पदः नश्शृण्वन्तु सिद्धिसाधनं श्रीमहागणपतयोभ्यो नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि अक्षतान् समर्पयामि मुखे आचमन्यं समर्पयामि स्थापयामि पूजयामि गन्धद्वारां दुरादर्शात् इष्टपुष्टिं करीषिणी ईश्वरी गुं सर्वभूतानां स्वामिहोपक्वये श्रिया सूचस्तपत्रं सुजराजकङ्कणं निशाचरो रक्षतो वृद्धिकङ्कणम् येन बद्धो महाबलः रक्षाबन्धनमाचरेत्
तच्चम्योरा वृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवेः स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं छीकादभेषजं शन्नो अस्तुभिपदेः स्वं चदुष्पताये साणुबुद्ध्ये तथा तन्मयेरणाय दक्षते ओवस्यवधमो रसः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि अक्षतान् समर्पयामि ओम दिदे क्रावरणकारकं पस्पु कुटुंबकुलवे ओम गन्धद्धारां दुरादर्शां इष्टपुर्याम् ओम गणान्त्वा गणपतिं भवामहे कविं कवीनमुपाश्रवस्तवं ज्येष्ठराजं ब्रह्मणस्पद आनः शृण्वन्तु श्रीदिसादनं श्रीमहागणपतयोभ्यो नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि తొండ మీద చెవుల మీద చేతుల మీద భుజాల మీద కాళ్ళ దగ్గర నీరు చిలకరించు ఓం విదే క్రామరణో కార్యం సురభినో ముఖాగరుతో ప్రాణాయో పుంషితారషదు आपो दिष्टामयो भुवः सानवुज्जे दधातनः मयेरनाय दक्षसे ओवस्यवधमोरसः तस्य भाचेति पस्पु कुङ्कुम गुडवे गन्धद्धारां दुरादर्शाम् इष्टपुष्टिं करेशिने ईश्वरीकुं सर्वभूतानां स्वामिहोपक्वये संकर्षणाय नमः वासुदेवाय नमः अनिरुद्धाय नमः हिंदी मुंबई दिल्ली हेडक्वार्टर शतां समर्पयाय नमः ओम गोविंदराय नमः ओम विष्णवे नमः ओम मधुसूदनाय नमः ओम देव చుట్టూ పెట్టు ఒకటే దగ్గర కాకుండా చుట్టూ పెట్టు ओम आचपत्रं पूजयामि ओम सुमुखाय नमः ओम सुमुखाय नमः ओम आच तोंడ మీద వస్తుంది ఆకు అది తింపేది లేకపోతే ఇటు చేసే శోభకర్ణాయ నమః హలో మిర్చి వాటర్ చూద్దాం రెండు చేతులకు తీసుకో ఇటు కొంచెం ओम सुमुखाय नमः एकदंताय नमः कपिलाय नमः लंबोदराय नमः ओम विकिताय नमः ओम केशवाय नमः ओम नारायणाय नमः ओम माधवाय नमः ओम गोविंदनाय नमः ओम केशवाय नमः ओम नारायणाय नमः ओम माधवाय नमः ओम गोविंदनाय नमः ओम विष्णवे नमः ओम विष्णवे नमः ओम मधुसूदनाय नमः ओम त्रिविक्रमाय नमः ओम वामनाय नमः ओम श्रीधराय नमः ओम ऋषिकेशाय नमः ओम पद्मनाभाय नमः ओम दामोदराय नमः ओम संकर्षणाय नमः ओम वासुदेवाय नमः ओम गजानाय नमः ओम गजानाय नमः ओम गणाधीक्षकाय नमः ओम विघ्नराजाय नमः ओम प्रमुखाय नमः ओम सुमुखाय नमः प्राज्ञाय नमः ओम मान्याय नमः ओम महाकालाय नमः
महापालाय नमः वीरंभाय नमः अंबजटाराय नमः अश्वग्रीवाय नमः मोदिकप्रियाय नमः विश्वएत्रे नमः विराट्पतये नमः ओम श्रीपतये नमः ओम शुंगारे नमः अश्वलवत्सलाय नमः ओम सर्वक्षेत्रे नमः सर्वसिद्धप्रदाय नमः पंचास्ताय नमः मोदिकप्रियाय नमः विश्वएत्रे नमः विराट्पतये नमः उन्नीतवेशिताय नमः समस्तजगधारे नमः नानाविधमन्त्रपुष्पं समर्पयामि दानपूज्य दधातरामये नराय दक्षते ओवः शिवतमो रसः ओम माः ओम जनः ओम तपः ओम गुरुतत्त्वं तस्य भूवरेण्यं भर्गो देवस्य प्रियकान्ताय कल्याणनिधये निधये श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलं सहस्रवीरसंवरसं అమ్మ బక్కాయ నీ నాకు ఇష్టమే పడవను देखो बैठू पापो हम पाप कर्मादम पाप संभवा అక్క పిలుస్తుంది शांतिरस्तु विघ्नमस्तु रोज చేస్తా రోజా ఒక్క రోజు మొదటి రోజు తీసే రోజు రమ్మంటే తీసే ఫోన్ చేస్తా ఏం కాదా ఎవరు కొబ్బరికాయ కొట్టే సేమ్ కొద్ది కొద్ది చేసుకోవాలి ఇష్టం లేదు ఒక వంది చిన్న పిల్లలే పని ఏం కాదు అందులో కొంచెం తీసుకోండి సాపు కొరి సాపు కొరి అగర నయం వేయండి 500 ఆడాలి మందులు గీయకుంటే अरे बांधले यार కొబ్బరికాయరా কথা না పిల్లం ఉబ్బరమైతుందన్నా తింటారే